श्री विष्णु सहस्रनाम। ओम विश्वं विष्णु वसत्करो भूत भव्य भवेत् प्रभुः भूत कुभूत भूभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो च क्षर एव च जोगाजोग बिन्धां नेत्र विधान पुरुषेश्वरः नरसिंह वपु श्रीमान् केशव पुरुषोत्तमः सर्व सर्व शिवः स्थाणु भूतादि विनिभव्यः सम्भवो भावनो भर्ता प्रभचः प्रभुरीश्वर स्वयंभू शम्भुरादित्यः पुष्कराख्यो महात्मनः अनादि निधनो धाता विधाता धातु भूभमः अप्रमेयो हृषिकेशः पद्मनाभो मरुत्प्रभुः विश्वकर्मा मनुष्टुष्टा स्तविष्टस्तवरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोभिताख्य प्रददनः प्रभुतस्ति कुरुधाम पवित्रं मंगलं परम् ईशानी प्राणनः प्राणो ज्येष्ठः श्रेयः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वर विक्रमी ध्वनि मेधावी विक्रमः क्रमः अनुभवो दुराध्यक्षः कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजा इव अह संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धिः सर्वा विरच्युतः वृषाळ पीरमेयात्मा सर्वयोग विनिश्रुतः वस्तु वस्तु मनासत्यः समात्मा संवितः समः अमोघः पुंडरीकाख्यो विश्वकर्मा विश्वाकृति रुद्रो बहुशिरा बभ्रु विश्वजोनि सुविश्रवः अमृतः शाश्वतः तास्वरारोहो महातपाः सर्वगः सर्वविभानु विश्वक् सेनो जनार्दनः बोधो वेद निदव्यांगो वेदांगे वेदवित् कवि लोकाध्यक्षः शराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दष्ट चतुर्भुजः भाजस्नु भोजनं भुक्त्वा सहिष्णु जगदादिजः अनघो विजयो जेरा विश्वजोनि पुनर्वस्तः उपेन्द्र वामनः पार्श्वर मोघो शुचिरुजितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो जमः वेद्यो वेद्य सदा जोगी विरहा माधवो मधुः अत्तन्द्रियो महामायो महात्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाराभूतिः अनिर्देश्य वय श्रीमान् मेयात्मा नहाद्रिधुक् महेश्वासो महीभर्ता श्रीनिवासः शताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दा गोविन्दाङ्पतिः मरीचि वमनो हिंसः सुपर्णो भुजगोत्तमः हिरण्यनारः सुतताः पद्मनाभः प्रजापतिः अमृत्य सर्वदृक्सिंहः सन्धाता सिद्धिमान् स्थिरः अजो दुर्मक्षणस्रष्टा विश्रुतात्मा सुरारिहा गुरु गुरुतमो धाम सत्यः सत्यपराक्रमः पुरुषो निमिपः स्नग्नि वाचस्पतिरुदिरधिः अग्रणी गामना श्रीमान् धायो नेता स्मरणः सहस्रमूर्धा विश्वात्मा सहस्राख्यः सहस्रपात् अवर्तनो निवृत्तात्मा संवृतः संप्रवन्नः अहं संवर्तको वह्नि ललितो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वसुरा विश्वभृदरु
सत्कर्मा सत्कृतः साधु जह्नु नारायणो नरः असंख्यो यो प्रमेयात्मा विशिष्ट शिष्टकृच्छिभिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धः साधनः वृक्षा हि वृक्षभो विष्णु वृक्षपर्वा वृक्षोदरः बन्धनो बन्धमानश्च विदिक्तश्रुतिसागरः सूरजो दुर्धरो वाग्नि महेन्द्रो वसु तथा वसु नैकुरूपो ब्रूरद्रूपी विष्णुः प्रकाशनः अजो स्तजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्ध स्पष्टाक्षरो मंत्र चंद्राश्चु भास्करद्युतिः अमृता शुभवो भानुः शशबिन्दु सुरेश्वरः औषधं जगतः मेतुः सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनोन्नलः कामः कामकृत् कान्तः कामः कामप्रद प्रभुः जुगादकृत् जोगावर्ते नौका माये महासनः अदृश्ये व्यक्तरूपश्च सहस्र भवन्तजत् इष्टो वैशिष्ट शिष्टेशः शिखण्डी बभ्रुहसो वृखः क्रोधाः क्रोधकृत् कर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणोदो वासवनृज अपाङ्निधिरधिष्ठान मम्रमतः प्रतिष्ठितः स्कन्धः स्कन्धधरो धैर्यो वरदो वायुवाहनः वासुदेव बृहभानु रादिदेव पुरन्दरः अशोकस्तारणस्तारः शूरः शैरिजिनेश्वरः अनुकूलः सत्यवर्ती पद्मपद्मनिभेषण पद्मनाभो विदाध्यक्ष पद्मनाभ शरीरभृत् महर्षि चाधो बुद्धात्मा महाख्यो गरुडध्वजः अतुल शरभोरिम समसंज्ञ हरिहरि सर्वलक्षणलक्षणो लक्ष्मीवान् समितज्ञयः विशरो रोहितो मार्गो हेतुदा मुदरसहः मरधरो महाभागो वेगवानुमितासनः उद्धवः क्षोभणो वेदः श्रीगर्भ परमेश्वरः करणकारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानः स्थानवोध्रुवः परद्धि परमस्तुष्ट पृष्ठ शुभेषणः रामो विरामो निराट्यो मार्गो नेये नयोनयः वीरः शक्तिः मतां श्रेष्ठे धर्मो विदुत्तमः वैकुण्ठ पुरुषः प्राणः प्राणव पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुः मुख्यजः ऋतु सुदर्शन कालः परमेष्टि परिग्रहः उग्रः संवत्सरो वक्षो विश्रामो विश्वदक्षिणः निस्तारस्तावरस्ताणु प्रगाणं मितमव्ययम् अर्थो अनर्थो महाकाशो महाभोगो महाधनः अनिर्वीणस्तविष्टो भूधर्मो जूपो महासुखः नक्षत्रनेषि नक्षत्री क्षमः क्षमो समीहनः यज्ञ इज्यो महेजस्ति क्रतुशक्रं शताङ्गतिः सर्वदस्य विमुक्तात्मा सविज्ञ ज्ञानामृतमं सुभक्तः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहर जितक्रोधो वीरबाहु विदारुण स्थापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वस्तरो वस्त बलोष्टि रत्नगर्भो धनेश्वर धर्म गवधर्म कृधर्मी सत्क्षरमक्षरम् अभिज्ञता सहस्र सुविर्धाता कृतलक्षणः गभस्ति नेमि सत्त्वस्तः सिंहो भूत महेश्वरः
आदिदेवो महादेवो देवेशो देवभूद्गुरु उडरो गोपति गुप्ता ज्ञानगम्य पुरातनः शरीरभूत भूभोक्त कपीन्द्रो भूरिदक्षिणः सेमपो मृतपः सोमः पुरुजित् पुरुषोत्तम विनयोजय सत्यसन्धे दशाः सात्वताम्पति जीव विनयता साखी मुकुन्दो मितविक्रमः आम्भो निरन्तरात्मा महोदधि स्वयन्तकः अजो महाः स्वभाव्यो जिता मित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञ मेदिनीपतिः त्रिपद सुअधिष्ठाध्यक्षो महाशृंग कृतान्तकृत् महावराहो गोविंद सुषेणः कनक कनकांगनी गह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेदाः स्वङ्गो जितः कृष्णो दृढः संकर्षणेच्युतः वरुण वारुणो वृक्ष पुष्कराख्यो महात्मनः भगवानन्दी वनमाळी हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुगतिशतमः सुधन्वा खञ्जपजिषुदारुण द्रविणप्रदः दीपस्फुक सर्वदृक् व्यासो वचस्पतिरजोनिकः स्त्रीसीमा समगा साम निर्वाणं भिक्षजं भिक्षन् सन्न्यास कृतमः शान्तो निष्ठा शान्तिपरायण शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेश्वरः गोहितो गोपति गुप्ता वृक्षभासो वृक्षप्रियः अनिर्वर्त निवृत्तात्मा संक्षेप्ता खेतकृत् शिवः श्रीवत्स वक्ष श्रीवास श्रीपति श्रीमतीश्वरः श्रीधः श्रीशः श्रीनिवास श्रीनिधि श्रीविभाविनः श्रीधर श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः सौख्यः स्वङ्ग्यः सती नन्दो नन्दिज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति सन्नसंशय भवन्नः सर्वतः चक्षुरनिश शाश्वत स्थिरः भ्रूणायो भूक्षणो भृति विशोकः शोकनाशनः अचिस्माच्चितः कुम्भो विशुद्धात्मी विशोधनी अनिरुद्धो प्रतिरथः प्रद्युम्न मितविक्रमः कालनेमि निहावीरः शौरी सुरजनेश्वर त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेवः कामपालः कामाकान्तः कृताममः अनिर्देश्य वपु विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्य ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मादिबुद्धिनः ब्रह्मविद् ब्रह्मणो ब्रह्मा ब्रह्मज्ञ ब्राह्मणप्रियः महाक्रमो महाक्रमी महातेजो महारोगः महाक्रतु महाजज महायज्ञो महाहविः स्तव्यप्रियस्तोत्रं स्तुतिः स्तोत्रः रणप्रियः पुण्यं पुरयिता पुण्यकीर्तिरमनामयः मनोजदस्थितकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहरिः सद्गति शक्तिः सता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठो सन्नवासः सुजासुनः भूतवासो वासुदेवः सर्वासुविलयो नलः दर्पहा दर्पदो दृप्तो दुर्धरो था पराजित विश्वमूर्ति महामूर्ति दीप्तमूर्तिमान् अनेकमूर्तिरव्यक्त सत्तमूर्ति सताननः एकोनैकः सर्वः किह यत् सत्पदमत्
मन्नुत लोकबन्धु लोकनाथो माधवो भक्तवत्सल सुवर्णो वर्णो हेमाङ्गो वराङ्गश्च ख्यदनाङ्गदी विरहा विषमः शून्यो धृता शिरश्चञ्चलः अमानिमो नदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजोधन्या सत्यमेधधराधरः तेजो वृक्षो द्युतिधरः सर्वशस्त्रभूतात्म्बर प्रगहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुश्चतुर्भुः चतुर्गतिः चतुरात्मा चतुर्भावश्च चतुर्वेद विवेकपात् समर्थो निवृत्तात्मा दुर्जय दुरतिक्रमः दुर्लभ दुर्गमो दुर्गो बुरावासो दुरारिहा शुभाङ्गो लोकोसारङ्ग सुतन्तु सन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवः सुन्दरः सुन्दो रत्ननाभः सुलोचना अर्केबाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षेभिः सर्ववागीश्वरेश्वरः महाज्ञादो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पपन्य पावनोन्नीला अमृतांशेऽमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुब्रतः सिद्धः सत्जित् शत्रुतापनः न्याघ्राधो दम्भुरोऽस्युत अश्वत्थः स्वाणुरान्द्रनसुवनः सहस्रजिः सप्तजिह्वः सप्तेधा सप्तवाहनः अमृतरनघो चिन्तभ्योऽय कुभयो नाशनः अणुबृहत् शूणः स्थूलो गुणभुन्नि गुणो महान् अद्भुतः स्वधतः श्वासः प्रागवंशो वंशवर्धन गरभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपशोवायवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयता दमः अपराकात् सर्वशः नियन्ता नियमोज्जमः सत्त्ववान् सात्त्विकः शस्यः धर्मपरायणः अभिप्रायप्रियाहो प्रायकृत् प्रीतिवर्धनः वहाय सगति सुरुचि हुतभृग् विभुः रविविरोचनः सूर्य सविता रविलोचनः अनन्तो हतुभुक् भोक्ता सुखदो नैकजोग्रकः अनिर्वर्ण सदामर्षि लोकाधीष्टामद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्तिभुक् स्वस्तिदक्षिणः अरौद्रकुण्डलीचक्री विक्रम्युजितशासनः श्रद्धातिगः शब्दशः शशिरः सर्वरिकरः अक्रूरपेशैला वक्ष्यो दक्षिणः क्षमीणम्बरः चिद्वतमो वितभयः पुण्यश्रवणकीर्तन उभानगो दुष्कृतिः पुण्यदुःस्वप्ननाशनः विरहा रक्षणः सन्तो जीवनः पर्यवस्तितम् अनन्तरूपोऽनन्त सृजितमनुभयापहः चतुरस्रो गभीरात्मा विदिशो व्याधिशोदिशः अनादिभूभुवोलक्ष्मी सुवीरो सुचिराङ्गदः जनको जनजन्माधिभिः मोभीमपराक्रमः आधार निलयो धाता पुष्कहासः पजागरः उद्धरः सप्तधाचारः प्राणतः प्रणवपणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवन ततं तत्त्वविद् जन्म मृत्युजरातिगः भूभुवः
स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपति यज्वा यज्ञज्ञो यज्ञवाहनः यज्ञभूत यज्ञकृत यज्ञी यज्ञभृगु यज्ञसाधन यज्ञत्रकुट यज्ञगुह्य मन्मन्माद एव च आत्मजोनिः स्वयं जातो वैश्यानः सामगायन देवकीनन्दनः स्रष्टा क्षतिसः पापनाशनः शङ्खभुन्नन्दकी चक्री साङ्गध्वनिगदाधरः रथाङ्गपाणिरक्षोभोः सर्वप्रहारणायुधः। इति श्रीसहस्रनामस्तोत्रसमाप्तं। फलश्रुतिः इति तं कियन्नयस्य केशवस्य महात्मनः नाम्ना सहस्रा दिव्यानामशेषणप्रकीर्तनं जयिदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् समुत्रेतः मानवः। वेदान्त गो ब्राह्मण स्यात् क्षत्रियो विनयी भवेत् वेश्या धन समृद्धिः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मर्थी चार्थ प्राप्नुयात् धर्मात्मा प्राप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाः शक्तिमानः जः सदोत्थाय शुचिस्तर्गतमानसः अहसं वासुदेवस्य नामामेतच्च परिकीर्तयेत् यशः प्राप्नुततिह विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोति नूतमं नभयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्या रोगी द्युतिमान् बलरूपगुणान्वितः रोगाभ्यो मुच्यते रोगात् भक्षमुच्यत बन्धनाच्च भय न मुच्यतभीष्टस्तु मुच्यतापन्न आपद दुर्गान्यतिमरत्यानु पुरुषः पुरुषोत्तमं स्तुवन्नासहस्रेण नित्यं भक्तिं समन्वितः वासुदेवग्रयास्तत्त्व वासुदेवपरायण सर्वपापविशुद्धात्मा जातिब्रह्म सनातनं न वासुदेवभक्त्या नाम शुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते इमं स्तवमधियानं श्रद्धाभक्तिसमन्वित जुज्यतात्मा सुखशान्ति श्रीधृति श्रुतिकीर्तिभिः न क्रोधो नरमाश्चर्य बलोभो न भूमा शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्रौसन्द्राङ्क नक्षत्रादीन् दिशोदु महोदधिः वासुदेव देवस्य वीर्यणो विधुताळि महात्मनः ससुरा सुरगन्धर्वं यक्ष रगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलधृतिः वासुदेवात्मा ज्ञानः क्षेत्रं क्षेत्रज्ञ एव च सर्वगमा नामाचारः प्रथमं परिकल्पिते आचार प्रभाव्यो धर्मो धर्मस्य प्रभुरच्युतः रक्षयः पितरो देवा महाभूतानि धातवः नङ्गमा जङ्गम तेदं जगन्नारायणो भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्मत वेदाः सहस्राणि विज्ञानमेतत् सर्वजगन्नाथ एको विश्वमहाभूतं पृथग्भूतान्यनेकशः
त्रैलोक्यान् व्यापी भूतात्मा भूते विश्वभुगव्यः इमं स्तुवं भगवते विष्णो व्यासेन कीर्तिनं पठेज्जयी छेदपुरुष श्रेयप्रायसुखानि च विश्वेश्वरमजं देवं जगत्प्रभुदाप्ययं भजन्ति ये पुष्पराख्यं न ते यान्ति पराभवम् एष निष्कण्टकपन्था यत्र संयुजितः हरिः कुपथं तं विजानीयाद् गोविन्दगहितगमः इति श्रीविष्णुसहस्रनाम स्तोत्रस्य फलश्रुतिसम्पूर्णम्।